तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुरुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना वधुना पटा पटा कम्बा कम्बा रङ्ग रङ्ग मोदा मोदा धम्मा धम्मा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुरुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना वधुना पटा पटा कम्बा कम्बा रङ्ग रङ्ग मोदा मोदा धम्मा धम्मा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुरुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता। Shiraraya Vajrapani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Viduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benjrimba Benjrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bike Chulu Tele Namo Ratnatrayaya Namo Vajra Vairavasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Benduryalam Krita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Viduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benjrimba Benjrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bike Chulu Tele Namo Ratnatrayaya Namo Vajra Vairavasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Benduryalam Krita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Viduna Baduna Pata Pata. Kamba Kamba, Ranga Ranga, Moda Moda, Dhamma Dhamma, Benzrimba Benzrimba, Pura Pura, Guna Guna, Avisha Avisha, Shigram Shigram, Mahavajra Bhairavo, Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bhike Chulu Tele Namo Ratnatrayaya Namo Benzra Vairovasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Benduryalam Krita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Biduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benzrimba Benzrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bhike Chulu Tele Namo Ratnatrayaya Namo Benzra Vairovasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Benduryalam Krita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Biduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benzrimba Benzrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara वज्रदुष्टं भयापः चुरु चुरु परिचुमाबिके चुलुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमाबा अत्र विशतु शरीरं किश्चिरायसि विदुना बधुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंज्रिम्बा बेंज्रिम्बा पुरा पुरा गुणा गुणा अविशा विशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्रदुष्टं भयापः चुरु चुरु परिचुमाबिके चुलुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमाबा अत्र विशतु शरीरं किश्चिरायसि विदुना बधुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंज्रिम्बा बेंज्रिम्बा पुरा पुरा गुणा गुणा अविशा विशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्रदुष्टं भयापः चुरु चुरु परिचुमाबिके चुलुतिले नमो रत्नत्रयय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय। तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बदुना पटा पटा कम्बा कम्बा रंगा रंगा। Moda moda Dhamma dhamma Benzrimba benzrimba Pura pura Guna guna Avisha avisha Shigram shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bhike Chulu Tele Namo Ratnatrayaya Namo Vajra Vairavasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Bendurya Alamkrita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehahi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Biduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benzrimba Benzrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha Churu Churu Parichuma Bhike Chulu Tele Namo Ratnatrayaya Namo Vajra Vairavasya Mahaganapatisya Vajra Shakti Parshupasha Hastaya Vajra Kanaka Vajra Bendurya Alamkrita Shiraraya Vajra Pani Ranupalaya Tadyatha Buru Buru Anaya Anaya Mahaganapati Laghu Laghu Ehahi Akrama Akrama Shariram Grihitam Grihitam Drishtama Drishtamaba Atra Vishatu Shariram Kischiraya Si Biduna Baduna Pata Pata Kamba Kamba Ranga Ranga Moda Moda Dhamma Dhamma Benzrimba Benzrimba Pura Pura Guna Guna Avisha Avisha Shigram Shigram Mahavajra Bhairavo Ganapati Ragyapayati Swaha. Tadyatha Om Vajra Prakara Vajra Prakara Vajra Dushtam Bhayapaha. चुरु चुरु परिचुमाबिके चुलुतेले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बधुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाबिके चुलुतेले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बधुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेन्द्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाबिके चुलुतेले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा बुरु बुरु अनया। गणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा वा अत्र विशतु शरीरं किश्चिरायासि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्राय प्रकराय वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रभैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा वा अत्र विशतु शरीरं किश्चिरायासि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्राय प्रकराय वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रभैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा वा अत्र विशतु शरीरं किश्चिरायासि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा। अविश्या अविश्या शीघ्रं शीघ्रं महावज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वज्रभैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंज्रिम्बा बेंज्रिम्बा पुरा पुरा गुणा गुणा अविश्या अविश्या शीघ्रं शीघ्रं महावज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वज्रभैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा अत्र विशतु शरीरं किश्चिरायसि विदुना बदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंज्रिम्बा बेंज्रिम्बा पुरा पुरा गुणा गुणा अविश्या अविश्या शीघ्रं शीघ्रं महावज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वज्रभैरवस्य। महागणपतिस्य वज्रशक्ति परशुपशा हस्ताया वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराया वज्रपाणिरनुपालाया तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा वा अत्र विशतु शरीरं किश्चिरायसि विदुना वदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्राय प्रकराय वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलुतिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताया वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराया वज्रपाणिरनुपालाया तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा दृष्टमा वा अत्र विशतु शरीरं किश्चिरायसि विदुना वदुना पटा पटा कम्बा कम्बा रंगा रंगा मोदा मोदा दामा दामा बेंजरिम्बा बेंजरिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकराय वज्राय प्रकराय वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलुतिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताया वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराया वज्रपाणिरनुपालाया तद्यथा बुरु बुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा। शरीरं गृहीतं गृहीतं दृष्टमा वा अत्र विशतु शरीरं किश्चिरायसि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा वा अत्र विशतु शरीरं किश्चिरायसि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा शीघ्रं शीघ्रं महावेज्र भैरवो गणपतिराज्ञापयति स्वाहा। तद्यथा ॐ वज्राय प्रकर वज्राय प्रकर वज्रदुष्टं भयापह चुरु चुरु परिचुमाभिके चुलु तिले नमो रत्नत्रयाय नमो वेन्द्रवैरवस्य महागणपतिस्य वज्रशक्ति परशुपशा हस्ताय वज्रकनका वज्रवेण्डुर्यालङ्कृता शिरराय वज्रपाणिरनुपालाय तद्यथा भुरु भुरु अनया अनया महागणपति लघु लघु एहि अक्रमा अक्रमा शरीरं गृहीतं गृहीतं दृष्टमा वा अत्र विशतु शरीरं किश्चिरायसि विदुना वदुना पटा पटा कम्बा कम्बा रङ्गा रङ्गा मोदा मोदा दामा दामा बेन्ज्रिम्बा बेन्ज्रिम्बा पुरा पुरा गुणा गुणा अविशा अविशा। शीघ्रं शीघ्रं महावज्रभैरवो गणपतिराज्ञापयति स्वाहा।